ॐ अथ श्री शिवसहस्रनाम स्तोत्रम्। ध्यानम्। शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमयभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहूतवहं चाण्डकुसुम वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। स्तोत्रम्। स्थिरस्थाणु प्रभुर्मः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् कचरो गोचरोर्दनः अभिवाद्यो महाकर्म तपस्वी भूतभावनः उन्मत्तवेशः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायसाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तहितात्मा प्रसादो हयगर्दभिः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतु ग्रहो ग्रहपतिर्वरः अत्रिरत्या नमस्कर्ता मृगबाणार्पणो नघः महातपः घोरतपः अदीनो दीनसाधकः संवत्सर्करो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वा साह काम एव च मन्त्रवित् परमनो मन्त्रः सर्वभावकरो हरः कमण्डलूधरो ध्वंसी बाणहस्तः कपालवान् असनि शतघ्नि खड्गी पट्टसी चायुधि महान् श्रुवहस्तस्वरूपश्च तेजस्तेजस्करो निधिः उश्लसि च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वसायी नभस्थलः त्रिजटी चीरवासश्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तञ्चर तिग्मन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्धचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नित्यप्रीतो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पासो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतनिद्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थो जितो वरः गम्भीरघोषा गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्बुभो सुतिष्ठळ दशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तिष्ठतापश्च हर्यस्वः सहाय कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वगृह एव च शिखिमुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्र विग्रहमर्ति गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः शूषणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी स्तुवस्तथा सर्वतुर्यनिनादी च सर्वतोद्यपरिग्रह व्यालरूपो गुहावासी गुहोमाली तरङ्गवीत् त्रिदशस्त्रीकालधृकर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासः सर्वसाधुनिसेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवैत् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हेमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्गग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यर्च देहश्च काहलिः सर्वकामदः सर्वकाशप्रसादश्च सुबलो बलरूपघृत सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपातिहवसः खगः रौद्ररूपो सुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः। मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः। पक्षि च पक्षरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मनदः कामो ह्यस्वत्थोऽर्थकरो यशः। वामदेशस्ववामश्च प्राग्दक्षिणश्च वामनः। सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धिसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम्पतिः। वज्रहस्तश्च विस्कम्भि चमुस्तम्भन एव च। वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकवान्। निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निहन्ता च कालो ब्रह्मपितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च। लिङ्गाध्यक्ष सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अव्यात्मानुगतो बलः। इतिहासः सङ्कल्पश्च गौतमोऽथ निशाकरः। दम्भो ह्यदम्भो वैदम्भो वत्स्यो वशकरः कली। लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः। अक्षरं परमं ब्रह्म बलवच्छक्र एव च। नीतिर्ह नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रिजेत्। वेदकारो मन्त्रकारो वेदवान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः। अग्निर्ज्वालो महाज्वालो अतिधूम्रो हुतो हवे। वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः। निहस्तथाङ्गलुब्धश्च शोभनो निर्वग्रः। स्वस्तिदः स्वस्तिभावश्च भागिभागकरो लघु। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां। महापातो महाहस्तो महाकायो महायशः। महाधुर्मो महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्ठश्च महाहनुः। महानासो महाकम्भुर्महाग्रीवः श्मशानभाक्। महावक्षा महोरस्को ह्यनन्त्रात्मा मृगालयः। लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः। महानन्दो महाद्रष्टो महाजिह्वो महामुखः। महानखो महारोमो महाकेशो महाजडः। प्रसन्नश्च महादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकारो वृक्षकेतुर्नलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अर्थवशीर्षसामास्य ऋक्सहस्रमितेक्षणः। वायुपाद्युजः गुह्यः प्रकाशो जङ्गमस्तथा। अमोघार्थः प्रसादश्च अभिगम्य सुदर्शनः। उपकारः प्रियः सर्वः कनकः काञ्चनक्षभिः। नाभिनन्दिकरी भावो पुष्करस्थपति ईश्वरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्मशयो भस्मगोप्ता भस्मभूस्तररुड्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रीशुक्लसम्पन्नः शुचिर्भूतनिवेशितः। आश्रमस्त्रक्रियास्वस्थो विश्वकर्म मतिर्वरः। विशालशाखस्तामोष्ठो ह्यम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्लः आयुश्चैवि परोपरः। गन्धर्वो ह्यधितिस्ताच्छर्य सुविज्ञेयः सुशारदः। परस्वधायुधो देव अनुकारी सुबान्धवः। तुम्बवीडो महाक्रोधो ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिद्रितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धन विमोचनः। स यज्ञारिः स कामार्मी महाद्रष्टो महायुधः। बहुधा निन्दितः सर्वः शङ्करः शङ्करोधनः। अमरेशो महादेवो विश्वदेव सुरारिहा। अहिर्बुध्न्यो विलाभश्च केचितानो हविस्तथा। अजयकपाचकापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरी धूर्मकेतुः स्कन्दो श्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्तवाष्टा ध्रुवोदर। प्रभावः सर्वगो वायुरर्यमा सविता रविः। उषङ्गुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णर्विभावी च सर्वकामगुणावः। पद्मनाभो महागर्भश्चन्द्रभक्तो नीलो नलः। बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणोषधः। सर्वर्षयो दर्भचारी सर्वेषां प्रणिनां पतिः। देवदेव सुखासक्तः सदसत्सर्वरत्नवेत्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो बकुलश्चन्दनक्षतः। सारग्रीवो महाजत्रुर्लोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थ छन्दो व्याकरणोत्तरः। सिंहनाद सिंहद्रष्ट सिंहगः सिंहवाहनः। प्रभावात्मा जगत्काल अस्थालो लोकहितस्तरु सारङ्गो नवचक्राङ्ग केतुमाली सभावनः। भूतालयो भूतपतिर्होरात्रमनिन्दितः वाहिता सर्वभूतानां नीलश्च विभुर्भुवः। अमोघः सन्तयो ह्यस्वो भोजनः प्राणधारणः घृत्मात्मतिमान्दश्च सत्कृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्रोमो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः शक्तो रतिर्नरः। महागीतो महानित्यो ह्यस्पसरो गणसेवितः महाकेतुर्महाधानुर्नक्सानुर्चलश्चलः। आवेदनीय आदेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधिपतिखेचरः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो देवी सुपर्वणः आषाढश्च सुषाढश्च ध्रुवतो हरिणो हरः। वपुरारर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारे विमर्शश्च सर्वलक्षणलिच्छतः। अच्छश्च रथयोगी च सर्वयोगी महाबलः समान्मायो समान्माय स्तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नभूतो रत्नाङ्गो महार्णव निपावनीत्। मूलं विशालो ह्रमृतो व्यक्ताव्यक्तपनो निधिः आरोहणोऽधिरोहश्च शीलधारी महायशः। सेनाकल्पो महाकल्पो योग योगकरो हरिः युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वाणपः पादो पिण्डो ह्यचलोपमः बहुमालो महामालः शशिहरसुलोचनः। विस्तारो लवणः कूप स्त्रीयुगः सफलोदयः त्रिलोचन विषण्णागो मणविद्यो जटाधरः। बिन्दुर्विसर्गः सुमुखः सरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधुनः। गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः। तलस्थालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः। मुण्डो विरूपो विक्रीतो दण्डी कुण्डी विकुर्वणः हर्यक्ष कुकुम्भो वज्रो शतजीवः सहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुर्सर्वाङ्ग शरण्य सर्वलोकृतः। पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतघ्निपापशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः। चन्दनी पद्मलानाग्रह सुरभ्युत्तरणो नरः कर्णिकार महास्रग्वी नीलमौलिः निपाघृतः। उमापतिरुमाकान्तो जाह्नवी दृगुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रेतात्मा प्रधानघृत। सर्वपार्श्वमुखत्राक्षो सर्वसाधारणो वरः चराचरात्मा सुच्छात्मा अमृतो गोवृषेश्वरः। साध्यार्षेर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गसुसंक्षेपो विस्तरः पर्ययो नरः। ऋतुसंवत्सरो मासः पक्षः संख्या समापनः कला काष्ठा लवा मात्रा मुहूर्ताः छपः क्षणः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमक्तव्यं पितामातः पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टमं निर्वाणं ह्लादनश्चैव ब्रह्मलोकपरागतिः। देवासुर्विनिर्माता देवासुरपरायणः देवासुरगुरुदेवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रय देवासुरगणाध्यक्षो देवासुरगणाग्रणिः। देवातिदेवो देवर्षि देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः उद्भित्तविक्रमो वैद्यो वीरजो नीरजो मरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो ग्रवरः सूक्ष्मः सर्वदेवस्तमोपयः। सुयुक्तः शोभनो वज्रे प्रासान्ना प्रभवोभ्यः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गे शृङ्गप्रियो बभ्रु राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थः सिद्धभूतार्थो चिन्तयः सत्यव्रतः शुचिः व्रताधिपः परमं ब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। इति श्री शिवसहस्रनाम स्तोत्रं सम्पूर्णम्।